विश्वामित्र गायत्री ओंकार तथा व्याहृतिभिः सहितः गायत्री मंत्रः। ओंकारस्य विषये किञ्चित् परिशीलितं तथा व्याहृतीनां विषये अपि किञ्चित् दृष्टम्। इदानीं त्रयः पादाः सन्ति। तत् सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। तस्य विषये किञ्चित् पश्यामः। नमस्ते उषा। नमस्ते भगिनी। त्रयः पादाः सन्ति। तत्सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। प्रायशः सर्वेषु स्तोत्रेषु मन्त्रः अस्ति, स्तोत्रमेव अस्ति। एतत् गायत्री मन्त्रः स्तोत्रमेव। देवं स्तौति, देवस्य स्तवनं भवति अत्रापि। तथा प्रायः सर्वेषु स्तोत्रेषु यथा वयं जानीमः किं भवति, तस्य मुख्यस्तोत्रभागः भवति। अनन्तरं स्तोत्रस्य कारणं प्रयोजनं किम् इति भवति तत्र सर्वेषु, प्रायः सर्वेषु स्तोत्रेषु। अतः अत्रापि तदेव भागम् अपि द्रष्टुं शक्यते। अत्र प्रथमः पादः अस्ति तत्सवितुः वरेण्यं। सम्बन्धः इत्युच्यते प्रथमभागः। अनन्तरं कार्यम् अथवा प्रक्रिया, भर्गः देवस्य धीमहि, अत्र क्रिया अस्ति, धीमहि अत्र क्रिया। अनन्तरम् अन्तिमभागे, अन्तिमपादे प्रयोजनं, धियो यो नः प्रचोदयात्। तस्य कार्यस्य प्रयोजनं किं, मन्त्रस्य प्रयोजनं किं, मन्त्रजपस्य प्रयोजनं किम् इति उक्तं तत्र। मुख्यभागः मध्ये, द्वितीयभागः कार्यम् अथवा प्रक्रिया, धीमहि, अनन्तरं कस्य विषये किं धीमहि इति सम्बन्धं प्रदर्शयितुं प्रथमभागः तत्सवितुः वरेण्यम्। अनन्तरं प्रयोजनं, धिया यो नः प्रचोदयात्। स्तोत्रपठनेन प्रयोजनं किं भवति। अस्य प्रत्येकं शब्दस्य पदस्य अर्थं स्थूलतया पश्यामश्चेत् किं प्रकाशते अत्र। तत् इत्युक्ते किम्? तत् इत्युक्ते सामान्यतः संस्कृतभाषायां किं भवति? तत् परमात्मा। सामान्यतः प्रयोगे तत्शब्दवाक्यः परमात्मा। परमात्मा इति भवति। तत् इत्युक्ते तद् शब्दस्य नपुंसकलिङ्गे प्रथमा एकवचनम् अपि भवति तत् इति। तत्सवितुः वयं पश्यामः केवलं स्थूलरूपेण किं भवति
अर्थः कः भवति प्रत्येकं शब्दस्य तत् सः अथवा अग्रिमशब्दः अस्ति सवितुः इति। सवितुः अत्र विभक्तिः अस्ति षष्ठी विभक्तिः। सवितृ शब्दः सविता शब्द प्रथमा विभक्ति एकवचने सविता यथा पिता अस्ति पितृपिता सवितृ सविता यथा पितुः भवति षष्ठी विभक्तौ तथा भवति सवितुः। सवितृशब्दवाची परमात्मनः नारायणस्य इति षष्ठी विभक्तौ। यदि तत् इति तस्मिन् तस्य शब्दस्य पूर्वम् आगच्छति तत् सवितुः इति तदा समस्तपदं भवति इति कारणात् तत् शब्दः अपि षष्ठी विभक्तौ भवितुमर्हति। यथा वयं प्रयोगे वदामः खलु तद्बालकः तत्फलं तत्फलस्य तत्र समस्तपदं भवति। तद्बालकः इति वस्तुतः सः बालकः एव सः बालकः इति भिन्नपदे परन्तु समस्तपदे तद्बालकः इति भवति। तथैव अत्र तत् सवितुः इति समस्तपदं भवति चेत् तस्य सवितुः इति विग्रहवाक्यम्। तस्य सवितुः वरेण्यम् इत्युक्ते सर्वश्रेष्ठः वरः सर्वश्रेष्ठ एव वरेण्यं श्रेष्ठः अग्रेसरः। भर्गः इति भर्जनं करोति इति सामान्यार्थः। भर्जनं दहनं भर्जनम् इत्युक्ते दहनं करोति इति भर्गः। देवस्य यः देवः अत्रापि षष्ठी भवति। देवस्य धीमहि क्रियापदम् अत्र क्रियापदरूपं किम् अस्ति अनन्तरं पश्यामः। धीमहि सामान्यार्थः ध्यानं कुर्मः। धीमहि इति लकारः कः भवति महि वन्दे महि अत्र लकारः कः आत्मनेपदी रूपं लकारः कः भवति लट् लकारः न लट्लकारः वन्दते वन्देते वन्दन्ते वन्दे महि वन्दे वहि वन्दे महि अत्र विधिलिङ्गलकारः भवति। विधिलिङ्गलकार उत्तमपुरुष बहुवचनं धीमहि ध्यानं कुर्याम ध्यानकार्ये प्रवृत्ताः भवेम इति आशाभावेन अथवा विधिः अपि भवितुम् विधिः भवतु। विधिः इत्युक्ते आज्ञा। नियमः। अनन्तरं धियः इति कीदृशरूपं धीशब्दस्य धीः धियौ धियः धीं धियौ धियः। धियः यः नः प्रचोदयात् तत्र धियः बुद्धिः शब्दः स्त्रीलिङ्ग इकारान्त यथा मतिशब्दः अत्र धी शब्दः दीर्घ इकारान्त
धीः धियौ धियः धीं धियौ धियः द्वितीया बहुवचनं यथा बुद्धिः चित्तान् चित्तम् इति एकवचनं चित्तान् चित्तानि चित्तानि प्रचोदयात् धियः अस्माकं बुद्धिः कः प्रचोदयात् यः नः प्रचोदयात् अस्माकं चित्तानि यः प्रचोदयति अथवा प्रचोदयात् इति कीदृशरूपं पुनः लकारः कः प्रचोदयात् विधिलिङ्ग् द्विलिङ्ग् एव प्रायः विधिलिङ्ग् अत्र पुनः अस्माकं धियः चित्तानि बुद्धिः यः नः इत्युक्ते अस्माकं प्रचोदयात् प्रचोदयात् इति पुनः विधिलिङ्ग् अस्ति इति कारणात् पुनः प्रार्थना अथवा विधि अर्थे यः अस्माकं बुद्धिः प्रचोदनां कुर्यात् कथं कुर्यात् कुर्यात् इति प्रार्थनात्मक शब्दः प्रचोदयात् तं धीमहि तस्य ध्यानं कुर्मः इति स्थूलरूपेण अर्थः भवति प्रत्येकं शब्दस्य तत् इदानीं अत्र कर्मपदं वरेण्यम् इति न वरेण्यं नास्ति वेदमन्त्रः इति कारणात् अत्र विभक्तिप्रत्ययाः तादृशरूपेण न भवन्ति लकारः अपि तादृशरूपेण न भवति व्याकरणनियमाः न अत्र तेषां प्रसक्तिः साक्षाद्रूपेण भर्गः प्रथमाविभक्ति इति वक्तुं शक्यते कर्ता केवलम् अत्र मन्त्रः अस्ति इति कारणात् स्तोत्रं भवति स्तवनं भवति भर्गः देवस्य सवितुः वरेण्यं सर्वाणि पदानि विशेषणानि गुणं भगवतः गुणं वर्णयन्ति तादृश अत्र भर्गः प्रथमा विभक्ति देवस्य एकवारं द्वितीयपदं पादं तृतीयपादम् एकवारम् अन्वयः वदतु तत्सवितुर्वरेण्यं भर्गो देवस्य अन्वयः कथम् अन्वयः कथं भवति प्रचोदयात् क्रियापदं क्रियापदं तु प्रचोदयात् किं बुद्धिं प्रचोदयात्
तेषां प्रचोदयात् नः पट् प्रचोदयात् अन्वयः सवितुः देवस्य यद्वरेण्यं भर्गः नः धियः प्रचोदयात् तद्धीमहि। पुनः मंत्र वेदमंत्र अस्ति इति कारणात् पाणिनीयव्याकरणानुसारेण अर्थं न कुर्यात्। अत्र अन्वयः अवगन्तव्यम् अस्माभिः। सवितुः देवस्य वरेण्यं भर्गः सर्वे शब्दाः भगवतः गुणवाचकाः। वरेण्यं भर्गः सर्वे गुणवाचकाः। भर्गः अपि इदानीं धीमहि इति कुर्मः। धीमहि ध्यानं कुर्मः, ध्यानं कुर्याम, ध्यानकार्यं भवेत् इति अस्ति। कस्य ध्यानकार्यं भवेत्? देवस्य ध्यानकार्यं भवेत्। अत्र कीदृशदेवस्य? तत् सवितुः। सवितुः अपि षष्ठी वस्तु। तत् सवितुः देवस्य धीमहि। पुनः कीदृशदेवः इति उच्यते चेत् भर्गः वरेण्यम् इति गुणविशेषकपदे, गुणविशेषणपदे पदद्वयं। वरेण्यं भर्गः, यथा विश्वं भवति नपुंसकलिङ्गे तथा वरेण्यं। भर्गः सः एव भर्गः, यः देवः। तत् धीमहि, वरेण्यं धीमहि, भर्गः तस्य विशेषणम्। अत्र धीमहि पदरूपं किं? ध्यै इति ध्यानं, ध्यै धातुः। ध्यायति इति रूपं भवति। अत्र धीमहि कथम् आत्मनेपदं? परस्मैपदम् अस्ति तत्र, तत्रापि ध्यै अस्ति, परन्तु पुनः वेदमन्त्र इति कारणात् तत्र व्यत्यासः तस्मिन् पदप्रयोगे। आत्मनेपद धीमहि इति आगच्छति। ध्यानं कुर्मः विधिलिङ्गकारे। कीदृशं तत् इति उच्यते चेत् पुनः अत्र केवलं सवितुः देवस्य वरेण्यं भर्गः धीमहि धियः नः प्रचोदयात्। अत्र एकपक्षे अन्वयः। द्वितीयपक्षे सवितुः देवस्य यद् वरेण्यं भर्गः, यद् अध्याहारः करणीयः। तत् यदा भवति यत् भवति तत्र तत् यत्। सवितुः देवस्य यद्वरेण्यं भर्गः धीमहि। अर्थावगमनाय प्रयत्नं भवतु। अत्र सवितुः देवस्य यद्वरेण्यं भर्गः धीमहि तत् नः धियः प्रचोदयात्। सवितुः देवस्य यद्वरेण्यं भर्गः धीमहि तत् नः धियः प्रचोदयात् इति अन्वयः अपि भवति। अनन्तरं तदेव अन्यरूपेण भवति। यः सविता अस्ति नः धियः प्रचोदयात्, नः धियः अस्माकं धियः प्रचोदयात्।
तत् इत्युक्ते तस्य पुनः तत्सवितुः इति अस्ति कारणात् तस्य सवितुः देवस्य वरेण्यं भर्गा धीमहि। तस्य सवितुः देवस्य गुणाः के सन्ति वरेण्यं तथा भर्गः इति तस्य गुणवाचकपदे धीमहि तद्धीमहि वयं यः अस्माकं धियः प्रचोदयात् तस्य सवितुः देवस्य वरेण्यं भर्गः धीमहि। गुणः वरेण्यं भर्गः इत्युक्ते गुणवाचकशब्दाः। तस्य देवस्य वरेण्यं श्रेष्ठ भर्गः दहनं करोति इति। तत् पश्यामः एकवारं। तत् प्रथमशब्दः तत्। भर्ग इत्युक्ते भर्जनं करोति। किं भर्जनं करोति? पापभर्जनं। भक्तानां पापभञ्जकः। भर्जनम् इत्युक्ते दहनं। भर्जते आचनसमये भर्जनं भवति खलु, तैले भर्जनं। भर्जिका खाद्यं भवति। तदेव भर्जनं। पापनाशकः पापविनाशकः। पापनाशकः प्रथमशब्दः तत्। इदानीं तत् इति तत्सवितुः तस्य विशेषणम् अपि अस्ति, परन्तु तत् इति पुनः तत् शब्दस्य प्रत्येकं पदस्य अनेक अर्थाः भवन्ति। तत् इति पदस्य कः अर्थः? यथा तत्त्वम् असि, तनोति इति अर्थः। तत् तनोति इत्युक्ते तनोति तनादिगणे प्रथम धातुः तनोति। तनोति अर्थः कः? व्याप्नोति। तस्य कृदन्तरूपः तत्। ततः इत्युक्ते व्याप्तः एव, सर्वत्र व्याप्तः एव ततः। यत्र तत् इति स्तूयते परमात्मा तत् व्याप्तः इति एव अर्थः। सर्वत्र व्याप्तः ततः। विश्वक् इति अपि उच्यते खलु। विश्वक् इत्युक्ते विश्वक्सेनो जनार्दनः। विश्वक् गुरुक्रमः सर्वत्र व्याप्तः इति परमात्मनः ब्रह्मणः नाम। तनोति इति विस्तारणे विस्तृतः व्याप्तः। तत् इति प्रथमपदम् अस्ति। तस्य अन्यत् वैशिष्ट्यमस्ति किम्? गायत्री मन्त्रस्य प्रथमवर्णः कः? तकारः। तत्र प्रथमपादस्य प्रथमवर्णः तकारः। सवितुः वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। प्रथमवर्णः तकारः। अन्तिमवर्णः तकार एव इति प्रथमपदे पदम् एव सूचयति किं तत् इति। सम्पूर्णतः प्रत्याहार एव, short form for the entire all the three paras. तत् तदपि तस्य वैशिष्ट्यं तत्पदस्य। तत् इति व्याप्तः अर्थः। सवितुः सविता सवितृ ऋकारान्त लिङ्गशब्दः सवितृ। सवितृ इति सामान्यतः सूर्यस्य अपरं नाम।
सो स्थूलरूपेण गायत्रीमन्त्रस्य प्रतिपाद्यदेवता सूर्यः इति भाति। किमर्थम् अत्र सविता शब्दस्य सवितुः शब्दस्य प्रयोगः कृतः इति कारणात् प्रकाश सवितुः, परन्तु तस्य मूल अर्थः निष्पत्तिः कथं? सूर्य अपि सविता, किमर्थं सविता? निष्पत्तिः कथं तस्य? सूते, सु धातुः, सुधातोः निष्पन्नं पदं सूते इत्युक्ते जनयति, जननं कारयति इति कारणात् सविता सवितृशब्दः। लोकस्य जननं कारयति वृष्ट्यादि व्यवहारं कृत्वा वृष्टि आदि व्यवहारं कृत्वा सृष्टिकारणं भवति इति कारणात् सविता तस्य नाम, सूर्यस्य नाम। तो मुख्य जनकः तु परमात्मा, सूर्यस्यापि जनकः परमात्मा। इति कारणात् मुख्य प्रतिपाद्य देवता नारायणः एव। सवितुः प्रसेविता प्रकर्षेण सूयते अथवा सूते इति सविता सः। सर्वलोकप्रसवनात् सविता सः, सर्वलोकप्रसवनं करोति इति सविता। तादृशसवितुः, तादृशदेवस्य, पुनः अग्रे आगच्छति देवस्य एव शब्दः। देवस्य इति कः अर्थः? देवस्य बहु सुन्दर अर्थाः सन्ति अत्र। देवः इत्यर्थः कः? ददाति। दिव धातुः, सामान्य वयं जानीमः, दिव धातोः निष्पन्नं पदं देवः। दिव धातोः निष्पन्नं पदं देवः। दिव धातुः दीव्यति, प्रथमधातुः। दीव्यति इत्युक्ते किम्? दिवु क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मद स्वप्न कांति गति इत्यादि नानार्थेषु प्रयुज्यते दिवु धातुः। अर्थबाहुल्यम् अस्ति तत्र। दिवु क्रीडा, क्रीडति, दीव्यति इत्युक्ते क्रीडति, विजिगीषा विजयते, व्यवहारं करोति, व्यवहार इत्युक्ते क्रिया, सर्व जगत्सृष्टिपालन संहारक्रियादीन् करोति। अनन्तरं द्युति इत्युक्ते द्युः कान्तिः। स्तुतिप्रियः, मोदः
आनन्दमयः इति बहवः अर्थाः सन्ति अत्र। तत् देवः इत्युक्ते तदेव अर्थे क्रीडति क्रियाः कृत्वा क्रीडति व्यवहरति कान्तिमयः सकलगुणपरिपूर्णः इति देवशब्दार्थः। अनन्तरं भर्गः तत् सवितुः वरेण्यम् अपि अस्ति खलु मध्ये वरेण्यम् अर्थः कः? देववरेण्य इति वयं शृणुमः। वरेण्य इत्युक्ते श्रेष्ठ इति वयं जानीमः। श्रेष्ठः इति मुख्यतः। किमर्थं श्रेष्ठः सः? वरेण्यं श्रेष्ठः प्रधानः। किमर्थं श्रेष्ठः? तदेव अस्ति तत् इति कारणात्। सर्वत्र व्याप्तः सविता सर्वलोकप्रसवनं करोति सर्वलोकसृष्टिं करोति इति तस्य गुणवर्णनं कृतमस्ति पूर्वमेव। इति कारणात् सः वरेण्यः। वरेण्यं किमर्थं वरेण्यं? तत् व्याप्तः सविता इति कारणात् वरेण्यं प्रधानः प्रार्थनीयः। वरं वृ इति धातोः निष्पन्नं पदं वरेण्यं वृ वरणीयः। वरणीयः इति प्रार्थनीयः। इति वरेण्यं प्रार्थनीयः इति अस्य कारणात् वरेण्यं वरणीयः। सेव्यः इति सेव्यः। अनन्तरं भर्गः शब्दः कतिपयधातवः सन्ति अत्र। भृजि भर्जनधातोः अथवा भञ्ज आमर्दने नाशनम् इति अर्थः भवति। पापभञ्जनं करोति। कस्य पापभञ्जनं करोति? भक्तानां भजकानां भजतां पापनाशनं करोति इति कारणात् भर्गः। कुत्र भक्ताः इत्युक्ते याचकाः। अत्र याचनमेव अस्ति। अस्माकं धियः प्रचोदयात् अत्रैव अन्तर्गता प्रार्थना अन्तर्गता। अत्र अस्माकं प्रार्थनां संश्रुत्य अस्माकं धियः प्रचोदयात् इति प्रार्थनामन्त्रः। इति कारणात् प्रयोजनं किं? भर्गः अथवा विशेषणमपि भर्गः पापभञ्जकः सः। भृज्यते कामादिः अनेन अस्माकं संसारतापत्रयम् अथवा अस्माकं कामादि षड्रिपून् भञ्जते इति भर्गः इति एकः अर्थः। अन्यः धातुः अस्ति भ्राजृधातुः। दीप्तौ कान्ति इति अपि अर्थः। भर्गः इति तेजः इति अर्थः। तेजोमयः सूर्यादीन् ग्रहकायान् आकाशकायान् अपि सः प्रकाशयति इति सः भर्गः। तस्य पुरतः कस्यापि तेजः
लघु एव भाति, न्यूनः एव भाति इति सः भर्गः। अन्यथा किं कामरिपून् अथवा प्रकाशप्रदानेन दीप्तिमतः दीप्तिमान् इति कारणात् प्रकाशप्रदानेन अस्माकं अविद्यादिदोषाणां भर्जनं करोति, नाशं करोति इति कारणात् भर्गः इति उच्यते। बकारः भासयति इति अर्थं सूचयति। लोकान् प्रकाशयति, भासयति। रकारः रञ्जयति, मोदयति इति रकारस्य अर्थः। गकारस्य अर्थः गच्छन्ति अस्मिन् लोकाः तदा प्रलयकाले सृष्टिकाले पुनः आगच्छन्ति, तस्मात् इति गकार। गच्छन्ति आगच्छन्ति सर्वे लोकाः। अनन्तरं इति भर्ग। शब्दस्य भरग इति कस्मिंश्चित् भाष्ये उक्तमस्ति। तत् अन्यः विषयः अस्ति। भारत ज्ञानम् अपि आल्सो अपि अर्थः भर्गः। प्रकाशेत् ज्ञानं भवति। प्रकाशे ज्ञानं भवति। भारत इति शब्दस्य अर्थमपि इदानीम् अर्थः स्फुटः। भारत इति अस्ति खलु, भरग अस्ति, भारत इति अर्थः कः? वयं भारतीयाः भरतखण्डस्य भारतदेशस्य नाम कथम् आगतम्? जानन्ति? भारत भारत सामान्य अर्थः भवति भारत भा इत्युक्ते प्रकाशं, प्रियं, भारते प्रकाशे प्रियं भवति, ज्ञाने प्रियं भवति इति अर्थः। रतिः। भा इत्युक्ते प्रकाशः, ज्ञानं। तस्मिन् रतिः यस्य अस्ति सः भारतः, भारतदेशः। ते भारतीयाः। ज्ञाने रतिः, ज्ञाने आसक्तिः, जिज्ञासवः भारतीयाः। भरतचक्रवर्ती आसीत्, अनन्तरं भारत इत्यपि
सामान्य प्रसिद्धार्थः अस्ति, किन्तु भारत अन्य अर्थाः अपि सन्ति, यथा भार, रञ्जयति, भासयति, किन्तु भारत इत्युक्ते प्रकाशे ज्ञाने आसक्तिः, तत्रैव रतिः भारत। तत् सवितुः वरेण्यं वरणीयः प्रधानः उरु वरणे इति धातुः अथवा उरु वरणे व्रियते लोकैः व्रियते पूज्यते इति वरेण्यं। भर्गः पापनाशकः अथवा प्रकाशमान्। देवस्य पुनः देवः क्रीडति अथवा कान्तिमान् द्युतिमान् इति देवः। धीमहि धीमहि पदम् आत्मनेपदे प्रयोगः अस्ति। धीमहि ध्यानं कुर्याम, ध्यानं कुर्मः। अत्र अन्यः अर्थः अपि दत्तः। किं धीमहि इति धी इत्युक्ते भूमिः इति अस्ति अर्थः। धी इत्युक्ते ऐश्वर्यं, क्षम्यतां महि इत्युक्ते ऐश्वर्यं, तत्र भूमिः। धी इत्युक्ते दानं। भूम्यै समृद्धिं ददाति इति कारणात् धीमहि इति तस्य विशेषणमेव, तस्य गुणः इति अन्यः गुणः। इति अपि चिन्तयितुं शक्यते। धियः इत्युक्ते किं बुद्धिः अपि अर्थः। धियः यः न प्रचोदयात्, तत् सामान्य सरलार्थः अस्ति, परन्तु अन्यदृष्ट्या पश्यामश्चेत् धीं याति इति धियः। धीं याति इत्युक्ते गमयति, गच्छति अथवा गमयति। धीं याति ज्ञानं गमयति इति धियः इति तस्य विशेषणानि एव। सर्वाणि पदानि विशेषणानि इति यदि वयं चिन्तयामः तद् भिन्नभिन्न अर्थान् कर्तुं शक्यते। अत्र धियः धीं याति, ज्ञानं गमयति, ज्ञानं ददाति। यः इत्युक्ते वायुपदस्य अर्थः अपि, अथवा यशः, योगः। यः इत्युक्ते याति पदस्यैव रूपं। यः गमयति, पुनः किं गमयति? ज्ञानं गमयति अथवा यशः गमयति। अनन्तरं नः अस्माकं प्रचोदयात्, प्रेरयेत्, प्रेरणां कुर्यात् इति अर्थः। आहत्यार्थः कः भवति? यत् पूर्वमुक्तम् अन्वयप्रकारेण अन्वयानुसारं किं भवति? तत् सवितुः देवस्य वरेण्यं भर्गः। धीमहि यः नः धियः प्रचोदयात् इति यदि वयं वदामः
तदा प्रत्येकं पदस्य अर्थानुसन्धानं भवति चेत् उत्तमः। तथा तत् पुनः व्याप्तः सवितुः लोकप्रशमनं करोति तादृशस्य। अनन्तरं वरेण्यं प्रधानः वरणीयः श्रेष्ठः। भर्गः पापभञ्जकः अथवा कान्तिमान्। देवस्य द्युतिमान्। धीमहि ध्यानं कुर्मः यः नः अस्माकं धियः बुद्धिं प्रचोदयात् प्रेरयेत् इति संग्रहेण अर्थः। अनन्तरं किञ्चन वैशिष्ट्यमस्ति अत्र। किम्? मुख्यतः धियः यः नः प्रचोदयात् अत्र बहुवचने प्रयुक्तमस्ति। बहुवचने प्रयोगः। धियः बुद्धिः यः नः प्रचोदयात् अस्माकं बुद्धिः प्रचोदयात् इति। यदि एकः एव पुरुषः प्रार्थनां करोति अपि अत्र प्रार्थनायां मन्त्रे बहुवचनप्रयोगः कृतः अस्ति। नः बुद्धिः सः प्रचोदयात्। बहुवचनप्रयोगं किमर्थम् अथवा बहुवचनप्रयोगः किमर्थम्? पुनः अर्थः भवितुं शक्यन्ते। केवलं स्वार्थकारणेन प्रार्थना न कृता। अत्र केवलम् एकस्याः व्यक्तेः स्वार्थकारणात् एकस्य पुरुषस्य एव प्रयोजनं भवेत् इति हेतुना प्रार्थना न कृता, परन्तु सर्वस्य लोकस्य हितकारणात् मन्त्रः पठितः इति एकः अर्थः। सर्वे जनाः ये सन्ति लोके सर्वेषां प्रेरणा भवेत्। धियः उत्तम असतो मा सद्गमय। उत्तम गतिः अस्ति तस्मिन् मार्गे गमय इति यः न प्रचोदयात् प्रेरणां कुरु इति अर्थः। सामान्यतः संस्कृतभाषायां मनः माइंड प्राय आंग्लभाषा when we say when many people are there we refer to the mind as only one in the sentences, though there are different people, I mean many people, but when there is a mind in the sentence, our mind, it came into our mind. Generally it is used like that, and the same thing goes in Sanskrit also. Sanskrit bhashayam manah chittam asti chet यदि बहुजनाः सन्ति तदापि मनः चित्तम् एकवचने भवति। अस्माकं मनसि आगतः इति, अस्माकं मनस्सु आगतः इति
प्रयोगः न भवति. इट् केम् इन् टु अवर् मैण्ड् संस्कृतभाषायां. परन्तु अत्र धियः यः नः, अत्र नः इति बहुवचनप्रयोगे, परन्तु धियः इति यदि बुद्धिः अस्ति चेत् वस्तुतः एकवचने भवेत्, परन्तु अत्र बहुवचने कृतमस्ति. अस्माकं बुद्धिः प्रचोदयात्. अपरः विषयः नः इति अस्माकं प्रायः एकः पुरुषः संस्कृतभाषायां एका व्यक्तिः अस्ति चेत् एकवचनप्रयोगः एव भवति, परन्तु अत्र पुनः नः इति कृतमस्ति. संस्कृतभाषायाः वैशिष्ट्यमस्ति बहुवचनप्रयोगः वचनानि वयं जानीमः. एकवचनं, द्विवचनं, बहुवचनम्. एकं वस्तु अस्ति चेत् एकवचनं, द्वे वस्तूनि स्तः चेत् द्विवचनम्. अनन्तरं किमपि भवतु बहुवचनस्य प्रयोगः भवति. परन्तु आत्मनि बहुवचनस्य प्रयोगः भवति संस्कृतभाषायाम्. It is sometimes allowed to use bahuvachana for oneself, to refer to self. Vayam. Sarvadana, but that is allowed. So, atra naha iti kritamasti. Why is it allowed? Naha iti, we can think that it is asmakam. Means it is only one person praying. Maya prarthana kriyate. Parantu maya iti arthe आत्मनि बहुवचन प्रयोगः कृतः. नः इति, नः इत्युक्ते मम धियः बुद्धिः प्रचोदयात्. मम बुद्धिः इत्युक्ते किं? मम एण्ड् एकः वादः अस्ति किं संस्कृतभाषायाम् आत्मनि बहुवचनप्रयोगः किमर्थं साधु? Because again to remind us that when Atmani, when we refer to Atma, self, then it is not actually just one person. Because Atmani bahavaha indrabhimani devataha santi or santi. So devataha देवतानां प्रेरणया एव आत्मनः सञ्चलनं भवति, आत्मनः व्यवहारः भवति. अन्यथा केवलं एकाकी आत्मा अस्ति चेत् तस्य सञ्चलनं न भवितुं शक्यते. सर्वे देवाः सन्ति देहे शरीरे आत्मनि इति कारणात् तेषां साहाय्येन एव आत्मनः व्यवहारः देहादिक्रियाः सम्भवन्ति. इति कारणात् आत्मनि, संस्कृतभाषायाम् आत्मनि बहुवचनप्रयोगः साधु इति एकः वादः. तत्कारणादपि अत्र नः इति प्रयोगः प्रायः अस्ति आत्मनि एव. यदि बहुवचनप्रयोगः इति लोकस्य हितदृष्ट्या न क्रियते चेत् प्रयोगः केवल आत्मनि एव क्रियते चेदपि साधुरेव. धियः यः नः प्रचोदयात्.
इति एकः अर्थः। अत्र पादत्रये 10 शब्दाः सन्ति, अनन्तरं 24 अक्षराणि सन्ति। गणयतु तत्र 24 अक्षराणि, अनन्तरं 10 शब्दाः अपि सन्ति इति अस्माभिः द्रष्टुं पूर्वं। पुनः अग्रिमसप्ताहे तस्य किञ्चित् विवरणं पश्यामः। 10 पदानां वैशिष्ट्यं किं, प्रसक्तिः का, अनन्तरं 24 अक्षराणाम् अर्थः कः इति विवरणं किञ्चित् परिशीलयामः अग्रिमसप्ताहे।